ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति चणैरुण्णीर्महर्षिभिर्हृदिमं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य समासस्वरप्रकरणं पठन्तः स्मः। अस्य समासस्वरप्रकरणस्य अस्माकं क्रमे नवमः पाठः गतपाठः प्रवृत्तः। अत्र सर्वादौ विगतपाठे आरब्धस्य अहीने द्वितीया इत्येतस्य सूत्रस्य अहीने किम् इति नाम तत्र दलकृत्यं विचारितं। कान्तारातीतः इति पठितं। ततः अनुपसर्ग इति वक्तव्यं। नेह सुखप्राप्तः धाथ इत्यस्यापवादोऽयं। सम्यक्। ततः अग्रिमं सूत्रं पठितं। तृतीया कर्मणि कर्मवाचे क्तान्ते परे तृतीयान्तं प्रकृत्या भवति इति सूत्रस्य अर्थः दृष्टः। त्वोदासः रुद्रहतः महाराजहतः इमानि उदाहरणानि दृष्टानि। तत्र रुद्रः रगन्तः ऊणादिकरक् भवति अत्र इति दृष्टं। ततः कर्मणि किं रथेन यातः रथयातः इति च पठितं। तदनन्तरम् अग्रिमं सूत्रं पठितं। गतिरनन्तरः इति। सम्यक्। तत्र कर्मार्थक्तान्ते परे अव्यवहितो गतिः प्रकृत्या। सम्यक्। धाथ घञ् इत्यस्य अपवादः पुरोहितम् अनन्तरः किम् अभ्युद्धृतः। कारकपूर्वपदस्य तु सतिशिष्ट धाथादिस्वर एव दूरादागतः इत्यत्र व्याख्यायामपि महान् विचारः कश्चन अस्माभिः कृतः। तदनन्तरं तादौ च नितिकृत्यतौ इति अग्रिमं सूत्रं पठितं। तकारादौ नितित्तु शब्दवर्जिते कृति परे अनन्तरः गतिः प्रकृत्या इति सूत्रस्य अर्थः दृष्टः। अग्नेरायो नृतमस्य प्रभूतौ अत्र प्रभूतौ इति उदाहरणं पठितं। ततः सङ्गतिं गवोः सङ्गतिम् इति पठितं। कृत्स्वरापवादः अयं भवति इति तत्र उक्तं। तादौ किं प्रजल्पाकः निति किं प्रकर्ता तृजन्तः अतौ किम् आगन्तुः तत्र इति सर्वं विचारितं। तदनन्तरं कृति इति ग्रहणं कुतः इति विशेषतया तत्र अस्माभिः व्याख्यायां विमर्शः दृष्टः। ततः सूत्रं पठितं। तवै चान्तश्च युगपत् इति। तवै प्रत्ययान्तस्य अन्तः उदात्तः गतिः च अनन्तरः प्रकृत्या युगपच्चैतदुभयं स्यात् इति सूत्रस्य अर्थः दृष्टः। अन्वे तवा उ इति उदाहरणं दृष्टं। स्वरद्वयमत्र एककालावच्छेदेन उदात्तं भवति इति पठितं। ततः कृत्स्वरापवादः अयं भवति इति तत्र उक्तं। ततः अनिगन्तोञ्चतौ वप्रत्यये इति अग्रिमं तत्र सूत्रम् अस्माभिः पठितम्। अस्य सूत्रस्य अर्थः उदाहरणञ्च दृष्टम्। अनिगन्तो गतिः वप्रत्ययान्ते अञ्चतौ परे प्रकृत्या भवति। प्रकृतिभाव एव एषः स्वरप्रकृतिभावः। ततः ये पराञ्चः तान् पराञ्चः इति उदाहरणं तत्र दृष्टं। सम्यक्। दलकृत्यं प्रकृते विचारणीयम् अस्ति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। तत्र एवं तवै च अन्त उदात्त इति कथं पुनरन्तरेण उदात्तग्रहणम् उदात्तो भवति इत्ययमर्थः लभ्यते। शृणु। प्रकृत्या वर्तते तत्रैव अभिसम्बन्धः क्रियते। तवै प्रत्ययान्तस्य यः प्रकृत्याश्रयः स्वरः प्राप्तः सोऽन्तस्य भवति इति सः चोदात्त एवेति युगपदग्रहणं पर्यायनिवृत्त्यर्थम्। ततः अन्वे तवा उ इति उपसर्गश्चाभिवर्जम् इत्यनुरानुदात्तः
अनुः अनुदात्तः भवति इति। इत्यनुरनुदात्तः अनुः क्षन्तव्य इत्यनुराद्युदात्तः। अग्रे अनियन्तोञ्चतौ पराञ्च इति ऋत्विग् इत्यादिना क्विन् स च वकारमात्रं ककारादीनामनुबन्धत्वात् उदिनाम् इति नुं पराशब्दः आद्युदात्तः। सम्यक् इति तत्र एतावत् पर्यन्तः व्याख्याभागः च अस्माभिः तत्र पठितः। सम्यक्। अयं नवमः पाठः अस्माकं क्रमे अस्य समासस्वरप्रकरणस्य प्रवृत्तः। अधुना तावत् समासस्वरप्रकरणस्यास्य दशमः पाठः अस्माकं क्रमे आरब्धः भवति। तत्र अनिगन्तोञ्चतौ वप्रत्यये इत्यत्र अस्माभिः इदानीं दलकृत्यविचारः क्रियते। अनिगन्तः इति किं? प्रत्यञ्चोयन्तु इत्यस्ति। व्याख्याता कथयति प्रत्यञ्च इति कृदुत्तरपदप्रकृतिस्वरः। सम्यक्। नाम प्रकृते गतिकारको भवतु इत्येव भवति इति भावः। यतः प्रति इति इगन्ततां भजते गतिः। अतः प्रकृते अनिगन्तोञ्चतो प्रत्यये इत्यनेन गतिः प्रकृत्या न भवति इति भावः। तदेव उक्तं खलु मूले कृत्स्वरात् परत्वात् अयमेव इति कथयति। अत्र पाठभेदः अपि दृश्यते। क्वचित् अत्र चुस्वरात् परत्वादयमेव इत्युच्यते, परन्तु सः विचारः अग्रे वर्तते। वस्तुतः प्रथमं दलकृत्यं यद्दृष्टं प्रत्यञ्चोयन्तु तत्र तु कृदुत्तरपदप्रकृतिस्वरः एव ज्ञेयः। गतिकारो धातुकृत् इति। तत्र इदमुदाहरणम् अग्रे यद्दीयमानमस्ति खलु जहि वृष्ण्यानि कृणुहि पराचः इत्यत्र एतद् प्रयोगार्थम् एषा पङ्क्तिः उच्यमाना अस्ति का? कृत्स्वरात् परत्वादयमेव, परन्तु अत्र पाठभेदः दृश्यते। चुस्वरात् परत्वादयमेव इति। जहि वृष्ण्यानि कृणुहि पराचः कोऽर्थः? नाम प्रकृते चुस्वरः अर्थात् पूर्वस्य अन्तोदात्तता विधीयते येन सूत्रेण, केन? चौ इत्यनेन सूत्रेण। तत् सूत्रम् अस्माभिः पूर्वं पठितं। तदपेक्षया प्रकृतसूत्रं यत् अनिगन्तोञ्चतौ प्रत्यये इति अस्माभिः पठ्यमानं वर्तते, अयमेव तत्र भवति इति। एवं खलु। यथा पराचः इत्यस्ति। यथा पराच इति तत्र अनिगन्तत्वं भजते खलु। अतः तदेव नाम परा इति यद्वर्तते तस्य तु उपसर्गाश्चाभिवर्जमित्यनेन आद्युदात्तता भवति। पराचः इत्यत्र परा इति प्रथमपदं तत्र उत्तरपदम् अचः इति। एवं खलु। नित्यादिर्नित्यमित्यनेन अचः इत्यपि आद्युदात्ततां भजते। यथा क्विन् प्रत्ययः तत्र विहितः भवति इति वयं जानीमः। अत्र चौ इति स्वरेण परा इत्येतस्य अन्तोदात्तता प्राप्ता, परन्तु प्रकृतसूत्रेण अनिगन्तोञ्चतौ प्रत्ययेन एतत् परतः विद्यमानं वर्तते। अतः एतेन प्रकृते अनिगन्तस्य परा इत्येतस्य प्रकृतिभावः क्रियते। ततः तत्र अनुदात्तं पदमेकवर्जम् उदात्तादनुदात्तस्य स्वरितः स्वरितासंहितायाम् अनुदात्तानाम् इति च यत्र सर्वं भवति। सम्यक्। व्याख्याता अत्र कञ्चन विशेषं कथयन्नस्ति, तं वयं पश्यामः। कथयति चुस्वरस्यावकाशः, तदेव मूले पाठभेदः अस्ति इति उक्तं खलु। वस्तुतः स एव च पाठः तत्र युज्यते। अयं पाठः न युज्यते कृत्स्वर चुस्वर इत्येव। तत्र व्याख्याता अपि कथयति, पश्यन्तु, परत्वात् चुस्वरस्य अवकाशः दधिः च, नाम तस्य अन्यत्र अवकाशः वर्तते। यत्र गतिर्नास्ति
नाम यत्र गतिः नास्ति तत्र अवकाशः वर्तते चुस्वरस्य, अतः तस्य अनवकाशत्वम् अस्ति इति तु नास्ति। अग्रे कथयति अनिगन्तस्वरस्य अवकाशः पराञ्चः, पराच इत्यादौ उभयप्रसङ्गे परत्वात् अनिगन्तस्वर एव भवति। सम्यक्। न चायं युक्तः विप्रतिषेधः, चुस्वरः सतिशिष्टस्वरः बसंज्ञायामल्लोपे कृते प्राप्तत्वात्। सत्यं नायं विप्रतिषेधः, नाम अयं विप्रतिषेधः अस्ति इति नावगन्तव्यं। किं तर्हि इष्टिरेव चोः अनिगन्तेऽञ्चतावप्रत्यये इत्येव स्वरः इष्यते इति हरदत्तः, इहापि मूले परत्वात् इत्यस्य इष्टत्वादित्यर्थः इति अर्थः तत्र अवगन्तव्यः इति। परशब्दः इष्टार्थवाचकः इति अस्माभिः असकृतश्रुतं वर्तते खलु। एवं खलु। एतावान् तु विषयः अत्र बुद्धौ अवधारणीयः एव। पराचः इत्यत्र चुस्वरस्यापि अपवादः भवति प्रकृते, गतेः प्रकृतित्वं यद् अस्माभिः आरब्धं वर्तते तत् इति। अग्रिमं दलकृत्यं विचार्यते। वप्रत्यये किम् उदञ्चनम्। अत्र अनिगन्तं वर्तते प्रादिः, किम् उद् इति, तत्तु दकारान्तं, नाम इगन्तं नास्ति, अनिगन्तमेव अस्ति। परतः अञ्च धातुः वर्तते, परन्तु सः नाम ततः परतः वकारः अन्ते नास्ति, तत्र तु ल्युट् इति भवति, तस्य अन इति भवति, अतः वप्रत्ययान्तता अस्य नास्ति इति कृत्वा प्रकृतसूत्रेण गतेः प्रकृतिभावः न भवति इति अत्र विशेषः। एवं खलु। ततः प्रकृते कृतस्वरः एव भवति, कृतस्वरद्वारा गतिकारोदात् कृत्, एवं खलु। पूर्वपदप्रकृतिभावः भवति, दकारः यः भवति सः उदात्तः भवति, ततः अनुदात्तः, उदात्तादनुदात्तस्य स्वरितः इति स्वरितादिविधानं यथा पूर्वम् अत्रापि अवगन्तव्यं। सम्यक् इति अयमस्ति अत्र विशेषः। ततः अग्रिमं सूत्रमधुना अत्र पठामः। तच्च एवं न्यधी च। सम्यक्। न्यधी इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। च इति अव्ययपदं भवति। अनिगन्तोऽञ्चतौ वप्रत्यये इत्यतः अञ्चतो वप्रत्यये इति अनुवर्तते। ततः गतिरनन्तरः इत्यतः गतिः इति च अनुवर्तते। बहुव्रीहौ प्रवृत्त्या पूर्वपदमित्यतः प्रवृत्त्या पूर्वपदमिति च अनुवर्तते। अत्रापि चुस्वरादयमेव। अस्तु, तत् पश्यामः। मूल्यादौ सूत्रार्थं पश्यामः। सूत्रार्थः उक्तः वप्रत्ययान्ते अञ्चतौ इगन्तावपि न्यधी प्रकृत्या। न्यधी इति तु प्रथमविभक्ति द्विवचनान्तं खलु। सत्यं, मया एकवचनान्तं यदि उक्तं तर्हि सः प्रमादः। निश्च अधिश्च यण् न्यधी, यतः हरि इति भवति, एवं खलु। अतः एवमत्र अर्थः अवगन्तव्यः। वप्रत्ययान्ते अञ्चतौ इगन्ते, वप्रत्ययान्ते अञ्चतौ इगन्तावपि, नाम इगन्तौ स्तः एतौ उभावपि न्यधी प्रकृत्या, नाम इगन्तावपि एतौ गती अर्थात् गतिसंज्ञकौ प्रकृत्या भवतः इति भावः। किं कथयति व्याख्याता इति पश्यामः। अत्रापि चुस्वरादयमेव, नाम चुस्वरः प्राप्तः भवति परन्तु अयमेव भवति परत्वात् इति वा इति अर्थः। कृत्स्वरापवादौ योगौ, नाम कृत्स्वरापवादभूतौ इमौ द्वौ योगौ स्तः। अनिगन्तोऽञ्चतौ प्रत्यये न्यधिः च इति। अस्तु, उदाहरणं पश्यामः। न्यङ्मुत्तानः इत्यस्ति। अग्रे च कथयति उदात्तस्वरितयोर्यणः इति अञ्चते रकारः स्वरितः। सम्यक्। नि अञ्च क्विन् ऋत्विकदद्रिकसर्गद्दिगूष्णिकञ्चुजुगुञ्चाञ्च। सम्यक्। क्विनः सर्वलोपः भवति, एवं खलु। ततः वप्रत्ययान्तता अस्य भवत्येव।
नि इति गतिसंज्ञकः वर्तते। अङ् ञङ् इति सिद्ध्यति, नाम कुत्वादिकं सर्वं भवति, पुनः सर्वलोपः भवति। उपसर्गश्चाभिवर्जमिति नि इत्यनेन नि इत्यस्य उदात्तता भवति, समासः भवति, ततः नि इत्येतस्य प्रकृतिस्वरः भवति न्यधि च इत्यनेन नि इति उदात्तः भवति। अङ् इत्येतस्य शेषनिघातः भवति, एवं खलु। नि अङ् इत्यत्र यण् भवति खलु, ततः उदात्तस्वरितयोर् यणः स्वरितोऽनुदात्तस्य इत्यनेन अञ्च इत्यत्र यः अकारः वर्तते, नाम ञ वस्तुतः यणः यणानन्तरं यणः अनन्तरं ञ इत्यत्र विद्यमानः यः अकारः सः स्वरितः भवति। तदेव मूले उक्तं किम्, उदात्तस्वरितयोर्यणः इति अञ्चतेरकारः स्वरितः। सम्यक्। अधि इति इगन्तस्य अध्यङ् इति उदाहरणान्तरं वर्तते तत्र। अधि अञ्च क्विन् तावदेव अत्रापि तदेव पूर्वदेव सर्वापि प्रक्रिया भवति। प्रकृतसूत्रेण अधीति गतिसंज्ञकस्य इगन्तस्यापि प्रकृतिभावः भवति, ततः शेषनिघातादिकं यथा पूर्वम् अत्रापि अवगन्तव्यम् इति न्यधि च इति सूत्रतः अयं विशेषो भवति। ततः अग्रिमं सूत्रमधुना पठामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति, कथयति। ईषदन्य, मूले पश्यामश्चेत् ईषदन्यतरस्याम् इति भवति सूत्रम्। ईषदिति अव्ययं भवति, अन्यतरस्याम् इति सप्तमी विभक्तिप्रतिरूपकम् अव्ययं भवति। सम्यक्। तत्र बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः प्रकृत्या पूर्वपदमिति अनुवर्तते। स्पष्टत्वात् सूत्रार्थः न उक्तः मूले, व्याख्यात्रा तु उच्यमानः अस्ति, कथयति। ईषत् शब्दः पूर्वपदं प्रकृतिस्वरं वा स्यात्। ईषदिति यः शब्दः वर्तते सः पूर्वपदभूतः प्रकृतिस्वरत्वं प्राप्नोति इति भावः। अन्तोदात्त इति मूले पश्यन्तु, तत्र ईष आदौ उदाहरणमुक्तं खलु मूले, ईषत्कडारः, तथा ईषदिति इत्ययम् अन्तोदात्तः, नामस्य अन्तोदात्ततैव भवति इति भावः। कथं? फिट् स्वरेण फिषोञ् उदात्त, फिषोन्त उदात्तः इति पठितं खलु। एतदभावे समासान्तोदात्तत्वम् अन्यतरस्याम् इत्युक्तं खलु, ईषदन्यतरस्याम् इत्यनेन। अस्तु, तर्हि ईषत् कडार इत्यत्र ईषद् इत्यत्र षकारात् परतः यः आकारः सः प्रकृत्या तिष्ठति, ततः शेषनिघातः अनुदात्तं पदमेकवर्जमिति, ततः उदात्तादनुदात्तस्य स्वरितः स्वरितात् संहितायाम् अनुदात्तानाम् इति प्रचयश्च। एतदभावे समासान्तोदात्तत्वं पक्षे, तर्हि समासान्तोदात्तता अपि प्रकृते भवत्येव इति। ततः ईषद्भेद इत्यादौ कृत्स्वर एव। ईषदन्यतरस्याम्, ईषत् इत्युक्तं खलु, तर्हि ईषद्भेद इत्यादौ कृत्स्वरः कुतः कथयति। ईषद्दुःसुषु कृच्छ्राकृच्छ्रार्थेषु खल्, एवं खलु। नाम खलन्तः अयं वर्तते इति कृत्वा प्रकृते नाम तद् गतिकारकोदात् कृत् इति, अथवा तदेव यत् किमपि अस्माभिः अग्रे पठनीयं वर्तते, कृत्स्वरः, सः कृत्स्वरः अत्र भवति इति भावः। अयम् अत्र विशेषः भवति। अग्रिमं सूत्रं व्याख्याता कथयन्नस्ति खलु। अस्तु पश्यामः किं कथयति। कृत्स्वर एव इति, कृत्स्वर एव भवति इति भावः परत्वात्। अथवा ईषद्गुणवचनेन यदि प्रतिपदोक्तसमासग्रहणात् उपपदसमासे अस्य अप्रवृत्तिः इति, अस्य प्रवृत्तिः न भवति, कस्य? ईषदन्यतरस्याम् इत्येतस्य उपपदसमासे न भवति इति युक्त्या प्रतिपाद्यते। समीचीनम् इति अत्र केचन विशिष्टाः विचाराः उक्ताः। अग्रिमं सूत्रं पठामः। व्याख्याता अग्रिमसूत्रस्य उदाहरणस्यैव चर्चां कुर्वन्नस्ति। वयं तावत् सूत्रं पठामः। सूत्रं भवति
हिरण्यपरिमाणं धने इति। हिरण्यपरिमाणम् इति प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनम्। धने इति सप्तमीविभक्तेः एकवचनान्तं भवति। हिरण्यस्य परिमाणं हिरण्यपरिमाणं षष्ठी तत्पुरुषः अत्र समासः भवति। ततः ईषदन्यतरस्याम् इत्यतः अन्यतरस्याम् इत्यनुवर्तते। बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इति च अनुवर्तते। कः सूत्रार्थः इति चेत् मूले पश्यामः। सुवर्णपरिमाणवाचि पूर्वपदं सुवर्णपरिमाणवाचि अपेक्षितं वा प्रकृत्या धने, नाम विकल्पेन प्रकृतिभावं प्राप्नोति तादृशं पूर्वपदं यत् सुवर्णपरिमाणवाचि भवति। धनशब्दे परतः, धन इति शब्दः यदा परतः भवति तदा विकल्पेन च इदम् अस्तु इत्यस्ति। ततः उदाह्रियते। द्वे सुवर्णे इति मूले पश्यन्तु। द्वे सुवर्णे परिमाणम् अस्य इति द्विसुवर्णं तदेव धनं द्विसुवर्णधनं। सम्यक्। तर्हि अत्र पश्यन्तु, पूर्वपदं यद् वर्तते द्विसुवर्ण इति तत् परिमाणवाचकं वर्तते। धनशब्दः परतः वर्तते, अतः सुवर्णपरिमाणवाची यद् वर्तते तत् प्रकृत्या तिष्ठति। एवं खलु व्याख्याता कथयति, पञ्चकृष्णलको माशस्ते सुवर्णस्तु षोडश फलं सुवर्णाश्चत्वारः इति। नाम सुवर्ण इति कथं परिमाणवाचकत्वं भवति इति इत्यत्र शास्त्रीयाणि वचनानि कथयन् अस्ति। एतत् पूर्वमपि अस्माभिः क्वचित् प्रकरणे पठितमिति, परिमाणसन्दर्भे एव पठितमिति चिन्तयामि। द्विसुवर्णम् इति पक्षे समासस्वरः। तथापि प्रकृते नाम द्विसुवर्णं परिमाणं तदेव धनं द्विसुवर्णधनं। तर्हि द्विसुवर्ण इत्यत्र स्वरः कः? समासान्तोदात्तस्वरः एव वर्तते। एतद् द्विसुवर्ण पूर्वपदे अपि अत्र समासः वर्तते खलु, अतः तस्य अन्त्यः उदात्तः भवति। सः प्रकृत्या तिष्ठति। नाम यदा धन इत्यनेन समासः क्रियते द्विसुवर्णधन इति प्रातिपदिकमादाय, तदा तत्र प्रकृति नाम समग्रस्य समस्तपदस्य समासान्तस्वरः प्राप्तः भवति। परन्तु हिरण्यपरिमाणं धने इत्यनेन प्रकृतसूत्रेण पूर्वपदप्रकृतिस्वरः एव भवति। पूर्वपदं प्रकृते द्विसुवर्ण इति भवति। तत्र रण इत्यत्र विद्यमानः यः अकारः सः उदात्तः भवति। ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः भवति। ततः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं यथायथं भवति। अपि च तद् अस्ति खलु, किं स्वरितात् संहितायाम् अनुदात्तानाम् इति प्रचयः अत्र द्रष्टव्यः। अग्रे कथयति, किं बहुव्रीहावपि परत्वाद्विकल्प एव। कथयति अत्र तत्पुरुषाधिकाराभावात्। एवं खलु। तर्हि किम् उदाह्रियते? उदाहरणं तथा न दीयते। अत्र अस्माभिः स्वयं चिन्तनीयं। नाम अत्र द्विसुवर्णं च तद्धनं च इति विग्रहः क्रियते खलु कर्मधारया। यदि अत्र अस्माभिः द्विसुवर्णं धनं यस्य एवं बहुव्रीहि समासः क्रियते, तदापि प्रकृतसूत्रेण विकल्पेन पूर्वपदप्रकृतिस्वरः भवति। पक्षे तु समासान्तस्वरः भवति। यतः अत्र तत्पुरुषाधिकारः न भवति, तत्पुरुषे एव एषा व्यवस्था इति किमपि नास्ति इति भावः। सम्यक् इति अस्ति अत्र विशेषः। ततः अग्रे हिरण्यं किं प्रस्थधनम्। अत्र पूर्वपदं प्रस्थ इति परिमाणवाचकं तु वर्तते, परन्तु हिरण्यस्य परिमाणवाचकं नास्ति। नाम सुवर्णस्य परिमाणवाचकत्वम् एतन्न भजते। अतः प्रकृते पूर्वपदप्रकृतिस्वरत्वं न भवति, अपि तु समासान्तोदात्तस्वर एव भवति इति भावः। परिमाणं किं काञ्चन धनं।
प्रकृते काञ्चन शब्दः परिमाणवाचकः नास्ति एव। काञ्चनं च इति किमपि समासान्तरमत्र भवति। पूर्वपदं प्रकृते अत्र परिमाणवाचकत्वं नास्ति, अतः पूर्वपदप्रकृतिस्वरः न भवति, अपि तु समासान्तोदात्तस्वरः समासस्य इत्यनेन सूत्रेण भवति इति भावः। धने किं निष्कमाला, सम्यक्। प्रकृते धनशब्दः परतः नास्ति, मालाशब्दः परतः वर्तते, अतः पूर्वपदप्रकृते यद्यपि निष्कशब्दः परिमाणवाची भवितुमर्हति, भवति, सुवर्णस्य परिमाणवाचकत्वं भजते, परन्तु तत्र प्रकृते नाम धनशब्दः परतः नास्ति इति कृत्वा, नाम धनमिति उत्तरपदं परतः नास्ति इति कृत्वा पूर्वपदप्रकृतिस्वरत्वं न भवति, अपि तु समासस्य इत्यनेन अन्तोदात्तता भवति। समासस्य इति अन्तोदात्ततायाः पक्षे अपि तत्र शेषनिघातः तु न विस्मर्तव्यः। अनुदात्तं पदमेकवर्जम् इति व्यवस्था तु तत्रापि द्रष्टव्यैव। सम्यक्। ततः अग्रे अग्रिमं सूत्रमारभ्यमाणं वर्तते। व्याख्याता इङ्गितं करोति। प्रथमो, मूले पश्यामश्चेत् सूत्रं भवति प्रथमो चिरोपसम्पत्तौ इति सूत्रं दृश्यते। सूत्रस्य पदपरिचयः आदौ प्राप्तव्यः। तत्र प्रथमः इति प्रथमविभक्तेः एकवचनान्तं भवति। अचिरोपसम्पत्तौ इति सप्तमीविभक्तेः एकवचनान्तं भवति। नाचिरा अचिरा, अचिरा उपसम्पत्तिः, अचिरोपसम्पत्तिः, तस्याम् अचिरोपसम्पत्तौ एवं विग्रहः द्रष्टव्यो भवति। ईषदन्यतरस्याम् इत्यतः अन्यतरस्याम् इत्यनुवर्तते। बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इति पदद्वयम् अनुवर्तते। तत्र व्याख्याता कथयति अचिरोपसम्पत्तिः अचिरोपसंश्लेषः अभिनवत्वम् इत्यर्थः। अचिरोपसम्पत्तिः इत्येतस्य अभिनवत्वम् इति अर्थो भवति। तदाह अभिनवत्व इति मूलसूत्रार्थः द्रष्टव्यः। प्रथमशब्दः वा प्रकृत्या अभिनवत्वे इति, नूतनत्वे इति इतोपि सरलतया यदि कथयामि, अभिनवत्वार्थे प्रथमशब्दः विकल्पेन भवति। तत्र उदाह्रियते प्रथमवैयाकरणः एवं खलु। सम्प्रति व्याकरणम् अध्येतुं प्रवृत्ति इत्यर्थः। कथयति अग्रे च प्रथमशब्दः प्रथे अमजन्तः एवं प्रथधातोः अमच् प्रत्ययः अत्र भवति इति भावः। एवं किल। सः चित्, अतः चित्वात् चितः इत्यनेन अन्तोदात्तता भवति। कस्य? प्रथमशब्दस्य। प्रथमवैयाकरण इत्यत्र समासान्तोदात्तता प्राप्ता, परन्तु प्रकृतसूत्रेण पूर्वपदप्रकृतिस्वरः भवति। नाम प्रथम इत्यत्र मकारात् परतः यः अकारः वर्तते, सः अकारः तत्र उदात्तः भवति। ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः, ततः तत्र अन्य नाम उदात्तादनुदात्तस्य स्वरितः इति स्वरितत्वम्, अपि च तत्र नाम स्वरितात् संहितायाम् अनुदात्तानाम् इति च भवति। समीचीनम् इत्यस्ति विशेषः। अग्रे किं कथयति? अचिरेति किं? प्रथमो वैयाकरणः। सम्यक्। अचीति किमिति न तत्र वस्तु अचिरेति इति वक्तव्यं व्याख्यात्रापि।
अचिरोपसम्पत्तौ इति इत्यर्थः प्रथमवैयाकरणः वैयाकरणानाम् आद्यः मुख्यः वा यः प्रथमवैयाकरणशब्दः सः नित्यम् अन्तोदात्त एव। अतः अत्र प्रथमो चिरोपसम्पत्तौ अचिरोपसम्पत्तिः तत्र नास्ति इति भावः। सद्यः एव सः वैयाकरणेन सम्पन्नः वर्तते, वर्षाणि व्याकरणे यापितानि सन्ति, तदनन्तरं वैयाकरणः सम्पन्नः वर्तते इति भावः। सम्यक्। अतः वैयाकरणानां प्रथमः च अस्ति सः कश्चन यः कोऽपि तत्प्रसङ्गानुरोधेन भवति। समीचीनम् इति अयमस्ति अत्र विशेषः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। कतर मूले सूत्रं पश्यामः। कतरकतमौ कर्मधारये इति भवति। कतरकतमौ इति प्रथमाविभक्तेः द्विवचनान्तं भवति। कर्मधारये इति सप्तमीविभक्तेः एकवचनान्तं पदं भवति। एवं किल? ईषदन्यतरस्यामित्यतः अन्यतरस्यामित्यनुवर्तते। बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इति च अनुवर्तते। ततः सूत्रार्थः उच्यते। मूले वा प्रकृत्या शेषपूर्णेन सूत्रार्थः उक्तः वर्तते। वस्तुतः कर्मधारयसमासे पूर्वपदं यदि कतर इति शब्दः अथवा कतमिति शब्दः भवति तर्हि विकल्पेन तस्य पूर्वपदप्रकृतिसमासः भवति इति भावः। इति सूत्रस्यास्य अर्थः। कतरकठः व्याख्याता कथयति एतौ पूर्वपदौ कर्मधारय प्रकृतिस्वरो वा स्यातां कतरकतमौ डतरडतमयोः चित्वात् अन्तोदात्तौ। सम्यक्। अतः कतरकठः कतमकठः इति उदाहरणान्तरमपि द्रष्टव्यम्। उभयत्रापि रेफोत्तरवर्ति नाम कतर इत्यत्र रेफोत्तरवर्ती अकारः उदात्तः, कतमित्यत्र मकारोत्तरवर्ती अकारः उदात्तः। तदनन्तरम् अनुदात्तं पदमेकवर्जमिति शेषनिघातः उदात्तादनुदात्तस्य स्वरितः इति स्वरितविधानं स्वरितात् संहितायाम् अनुदात्तानामिति एकश्रुतिः यथा यथम् अवगन्तव्यं सर्वम्। अग्रे कथयति कर्मधारयग्रहणम् उत्तरार्थम् इह तु प्रतिपदोक्तत्वादेव सिद्धम्। सम्यक्। अत्र कर्मधारयग्रहणं न कृतं चेदपि चिन्ता नास्ति। कथयति कतरकतमौ जातिपरिप्रश्ने इति लक्षणप्रतिपदोक्तः प्रतिपदोक्तस्यैव ग्रहणम् इति प्रतिपदोक्तस्यैव ग्रहणमत्र भविष्यति, न तु कतरस्य कठः इति लाक्षणिकस्य। तदेव कथयति इति प्रतिपदोक्तः यः समासः तस्यैव ग्रहणं स च कर्मधारयः एव, तस्मान्नेहार्थः कर्मधारयग्रहणेन इति भावः। अतः कर्मधारयः अग्रिमसूत्रे अनुवर्तनाय प्रकृते एव पठितः। सम्यक् स्पष्टप्रतिपत्तिरपि अभूत् इति भावः। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पठामः। तत्र आर्यो ब्राह्मण इति इङ्गितं करोति व्याख्याता। मूले पश्यामश्चेत् सूत्रं भवति आर्यो ब्राह्मणकुमारयोः इति। तत्र आर्यः इति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं भवति। ब्राह्मणकुमारयोः सप्तमीविभक्तेः द्विवचनान्तं भवति। ततः कतरकतमौ कर्मधारये इत्यतः कर्मधारये इत्यनुवर्तते। ईषदन्यतरस्याम् इत्यतः अन्यतरस्याम् इत्यनुवर्तते। बहुव्रीहौ प्रवृत्त्या पूर्वपदमित्यतः प्रवृत्त्या पूर्वपदमिति अनुवर्तते। एवं खलु व्याख्याता कथयति ब्राह्मणकुमारयोः उत्तरपदयोः आर्यः पूर्वपदं प्रकृतिस्वरं वा स्यात् कर्मधारये इति विकल्पेन भवति। सम्यक्। उदाहरणं पश्यामः। आर्यकुमारः आर्यब्राह्मणः इत्यस्ति। कर्मधारयः अपेक्षितः। आर्यश्चासौ कुमारश्च आर्यश्चासौ ब्राह्मणश्च। समीचीनम्।
अतः एवं कथयति आर्यो ण्यदन्तत्वात् अन्तःस्वरितः ण्यत् तित्तित्स्वरितं नाम अन्तःस्वरितः भवति तित्स्वरितमित्यनेन इति भावः तित्स्वरितमित्यनेन कथयति अतः आर्य इत्यत्र र्य इत्यत्र विद्यमानः यः अकारः सः स्वरितः भवति ततः शेषनिघातः भवति ततः उदात्तादनुदात्तस्य स्वरितः तादृशी स्थितिः लभ्यते वा नास्ति उदात्तात् परतः अनुदात्तः स्यात् इति तादृशी स्थितिः नास्ति तर्हि शेषनिघातः तु भवति खलु ततः प्रकृते नाम स्वरितात् संहितायामनुदात्तानाम् इति एकश्रुतिः तु भवत्येव समीचीनम् अग्रे कथयति आर्यः किं परमब्राह्मणः सम्यक् अत्र आर्यशब्दः नास्ति परमशब्दः वर्तते अतः समासान्तस्वरः एव प्रकृते भवति समासस्य इत्यनेन ब्राह्मणादिति किम् आर्यक्षत्रियः अत्र आर्यशब्दः पूर्वतः यः अपेक्षितः सः तु अस्ति परन्तु क्षत्रियः इति परतः शब्दः यः वर्तते सः ब्राह्मणेतरशब्दः वर्तते ब्राह्मणकुमारः न तु ब्राह्मणशब्दः सः वर्तते न च कुमारशब्दः वर्तते आर्यकुमारः ब्राह्मणकुमारः इति अस्ति खलु अतः कर्मधारये एव एषा व्यवस्था भवति इति भावः सम्यक् समासान्तरे एषा व्यवस्था नास्ति इति भावः व्याख्याता किं कथयति आर्यो ब्राह्मण सूत्रार्थ उक्तः खलु अन्तःस्वरित तित्स्वरितम् इत्यनेन अग्रे कथयति ब्राह्मणादिति किमिति ब्राह्मणकुमारयोरिति किमर्थमित्यर्थः राजब्राह्मण इति कुत्र क्व एतत् अग्रे गतः अग्रिमसूत्रं प्रति गतः भवतु नाम आं तर्हि आर्यो ब्राह्मणकुमारयोः इत्यत्र यः विशेषः सः विशेषः सम्पन्नः अधुना अग्रिमं सूत्रम् अत्र पठामः तत्र मूले अस्ति सूत्रं राजा च समीचीनं राजा इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति च इति अव्ययपदं भवति सम्यक् तत्र कतरकतमौ कर्मधारये इत्यतः कर्मधारये इत्यनुवर्तते आर्यो ब्राह्मणकुमारयोः इत्यतः ब्राह्मणकुमारयोः इत्यनुवर्तते ईषदन्यतरस्याम् इत्यतः अन्यतरस्यां बहुव्रीहिः प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इति च अनुवर्तते सूत्रार्थः अवलोकनीयः मूले ब्राह्मणकुमारयोः परतः वा प्रकृत्या कर्मधारये कः राजा राजन् इति शब्दः कनिन्नन्तः भवति अतः नित्यादिर्नित्यमित्यनेन आद्युदात्तता तत्र भवति राजब्राह्मणः राजकुमारः सम्यक् कथयति राजशब्दो ब्राह्मणे ताद्धर्म्याद् वर्तते इति सामानाधिकरण्यात् कर्मधारयः ताद्धर्म्यात् ब्राह्मणार्थेपि राजशब्दः भवति इति भावः अतः सामानाधिकरणत्वं भवत्येव इति कृत्वा कर्मधारये नास्त्यापत्तिः इति भावः राजशब्दः कनिन् प्रत्ययान्तत्वाद् आद्युदात्तः सम्यक् अतः समासस्य अन्तोदात्तता या प्राप्ता भवति सा न भवति पूर्वप्रकृतिसत्त्वमेव भवति न लोपः तु भवत्येव जकारात् परतः यः अकारः भवति सः अकारः उदात्तः क्षन्तव्यः रेफात् परतः यः आकारः वर्तते सः आकारः उदात्तः भवति ततः शेषनिघातः उदात्तादनुदात्तस्य स्वरितः स्वरितात् संहितायामनुदात्तानाम् इति प्रचयः च भवति सम्यक् योगविभागः उत्तरार्थः उत्तरो विधिः राजशब्दस्यैव यथा स्यात्
आर्यशब्दस्य मा भूत् तदर्थं योगविभागः नाम पृथक्तया सूत्रद्वयं कृतं आर्यो ब्राह्मणकुमारयोः राजा च इति। यथासङ्ख्याभावोऽपि पृथक् योगकरणस्य प्रयोजनं ज्ञेयं। यदि एकमेव सूत्रं क्रियेत तर्हि आर्यराजभ्यां ब्राह्मणकुमार न आर्यराजानौ ब्राह्मणकुमारयोः इति सूत्रं कर्तव्यं भवेत्। तथा चेत् यथासङ्ख्यनियमप्रवृत्तिः स्यात्। तथा चेत् अपेक्षितानि रूपाणि सर्वेषु अर्थेषु यानि यानि वर्तन्ते येषु येषु निमित्तेषु वर्तन्ते तानि रूपाणि न लभ्येरन्। अतः यथासङ्ख्याभावार्थोऽपि अयं योगविभागः वर्तते। उत्तरसूत्रे च राजन् शब्दस्य तत्र अनुवृत्त्यर्थञ्च योगविभागः वर्तते इति प्रयोजनद्वयम् एकेन योगविभागेन साधितं वर्तते। अतीव चातुर्येण श्रीमतग्रन्थकारेण ऋषिणा नाम मूलग्रन्थकारेण अष्टाध्यायीकारेण इति भावः। समीचीनं। ततः अग्रे अग्रिमं सूत्रं पश्यामः। तस्य उदाहरणचर्चा एव व्याख्यात्रा क्रियमाणा वर्तते। वयं तु सूत्रमपि पठामः। सूत्रं वर्तते षष्ठी प्रत्येनसि। तत्र षष्ठी प्रथमाविभक्तेः एकवचनान्तं भवति। प्रत्येनसि इति सप्तमीविभक्तेः एकवचनान्तं रूपं भवति। प्रत्येनस् प्रतिगतम् एनः यस्य पूर्वं पठितमासीत् खलु। एनः नाम पापं। तत्र राजा च इत्यतः राजा इत्यनुवर्तते। ईषदन्यदर्शयाम् इत्यतः अन्यदर्शयाम् इत्यनुवर्तते। बहुव्रीहुः प्रभृत्या पूर्वपदम् इत्यतः प्रभृत्या पूर्वपदम् इति जानुवर्तते। सम्यक्। ततः सूत्रार्थः अत्र ज्ञेयः। षष्ठ्यन्तो राजा प्रत्येनसि परे वा प्रकृत्या। राजन् शब्दः यः षष्ठ्यन्तः वर्तते सः प्रत्येनसि इति शब्दे परतः प्रकृत्या भवति। राज प्रत्येनाः प्रतिगतम् एनः पापं यस्य व्याख्यातः कथयति यस्य प्रत्येनाः राज्ञः प्रत्येनाः एवं विग्रहः क्रियते। तर्हि पूर्वपदं प्रकृते षष्ठ्यन्ततां भजते समासव्यवस्थायाम्। एवं खलु। अतः तदेव राजन् इत्यत्र आद्युदात्तता भवति खलु नित्वात् कनिन्नन्तः अतः नित्वं भवति। अतः रा इत्यत्र आकारः उदात्तः शेषनिघातः उदात्तादनुदात्तस्य स्वरितः स्वरितासंहितायाम् अनुदातानाम् इति प्रचयादिकं सर्वं स्वरितादिकं सर्वमत्र यथापूर्वम् अवगन्तव्यम्। षष्ठी किम् अन्यत्र न व्याख्याता कथयति। अन्यत्र नाम क्व तद् कथयति व्याख्याता। राजा चासौ प्रत्ययनाश्च राजप्रत्ययना इत्यत्र न भवेत् तदर्थं षष्ठीपदग्रहणं कृतं वर्तते इति भावः। सम्यक्। इति अत्र अयं विशेषः भवति। ततः अग्रे व्याख्याता किं कथयति द्वितीयासमासोऽयं तद् अग्रिमसूत्रस्य विवरणे मूले यदुक्तं तत्र कथयन् अस्ति। वयं तावत् प्रकृते तत्र सूत्रम् आदौ पठामः। ते नित्यार्थे इत्यस्ति। ते इति सप्तमीविभक्तेः एकवचनान्तं भवति। नित्यार्थे इत्यपि सप्तमीविभक्तेः एकवचनान्तं भवति। समीचीनं। ततः सूत्रार्थः ज्ञेयः। ततः पूर्वम् अनुवृत्तिविचारः अत्र द्रष्टव्यः। ईषदन्यदर्स्याम् इत्यतः अन्यदर्स्याम् इत्यनुवर्तते। बहुव्रीहुः प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इति अनुवर्तते। कः सूत्रार्थः मूले सूत्रार्थः द्रष्टव्यः। क्तान्ते परे नित्यार्थे समासे पूर्वं वा प्रकृत्या। सम्यक्। क्तान्ते परे नित्यार्थे समासे नाम क्तान्ते परे नित्यार्थे नाम यस्य नित्यम् इति अर्थः भवेत्
एतादृशानां शब्दानां समासे तप्रत्ययान्तः यः शब्दः भवति सः यदि परतः भवति तर्हि पूर्वपदस्य विकल्पेन प्रकृतिस्वरः भवति इति भावः। उदाहरणं पश्यामः। नित्यप्रहसितः। सम्यक्। तर्हि तत्र प्रहसित इत्यनयोः द्वयोः समासः भवति। नित्यं प्रहसितः इति समासः कथयति। कालाः इति द्वितीया समासोऽयम्। एवं किल। तस्य सूत्रस्य उदाहरणमपि जानीमः, नाम सूत्रार्थं जानीमः खलु। नाम कालवाचिनशब्दाः द्वितीयान्ताः तान्तेन नित्यं समस्यन्ते। अनत्यन्तसंयोगार्थं वचनमित्युक्तमासीत् खलु। प्रमितः इत्यादीनि उदाहरणानि पूर्वं साधितानि खलु। अतः अत्र किं कथयति? नित्यप्रहसितः इति। तर्हि प्रकृते नित्यशब्दः कालवाचकः, नाम अनवरततया इति अर्थः। अतः प्रकृते तत्र मूले इतोपि कथ्यते नित्यशब्दः आद्युदात्तः। कथं? नि एतस्मात् त्यप् इति प्रत्ययः भवति। तद्धितेषु पठितं खलु। अतः नित्य इति शब्दः सिद्धः भवति। अयम् आद्युदात्तः। कुतः? उपसर्गश्चाभिवर्जम् इति फीटसूत्रेण उपसर्गस्य उदात्तता भवति। ततः अत्र प्रत्ययः अस्ति, सः पित् वर्तते, सः अनुदात्तः वर्तते। तर्हि इदानीं नि इत्यस्य नाम उदात्ततामादाय समग्रस्य नित्य इति शब्दस्य उदात्तता भवति वा? यत् त्यप् इति पित्वं भजते, तस्य पित्वात् अनुदात्तौ सुप्तितौ इत्यनेन अनुदात्तत्वमपि भवति खलु त्यपः इति। तर्हि स्वरनिश्चयः कः कर्तव्यः? नाम नित्य इति शब्दः वस्तुतः आद्युदात्तोऽपि वर्तते अन्तोदात्तोऽपि वर्तते इति वक्तव्यं वा? आद्युदात्तः तु अस्ति एव। सम्यक्। आं, तर्हि प्रकृतसूत्रेण पूर्वपदप्रकृतिस्वरः यदि क्रियेत तत्र नित्य इति ग्रन्थोक्तरीत्या नित्यशब्दः त्यबन्तः आद्युदात्तः इति यदुक्तम्, आद्युदात्तता यदि स्वीक्रियेत तर्हि प्रकृते तदेव किमुक्तं समासे, नाम नित्यार्थे समासे पूर्वं वा प्रकृत्या विकल्पेन प्रकृतिभावः स्यात्। परन्तु ततः अग्रे इतोपि कथ्यते हसित् इति थातादिस्वरेण अन्तोदात्तः। एवं खलु। अतः प्रकृते न हसित् इत्यत्रापि प्र इति अस्ति खलु। अतः प्रकृते समासान्तोदात्तस्वरः प्राप्तः भवति नित्यप्रहसित इत्यस्य। सः न भवति, परन्तु प्रकृते अत्र नाम ते नित्यार्थे इत्यनेन पूर्वपदप्रकृतिस्वरः एव भवति। अतः नि इत्यत्र विद्यमानः यः इकारः वर्तते सः उदात्तः तथैव तिष्ठति। ततः शेषनिघातः, ततः उदात्तादनुदात्तस्य स्वरितः, स्वरितात् संहितायाम् अनुदात्तानाम् इति इमाः अपि व्यवस्थाः तत्र अवगन्तव्याः भवन्ति। सम्यक् इति अस्ति। परन्तु नित्यः इति आद्युदात्तः इत्युक्तं खलु। अपि च अन्तोदात्तः अपि अस्ति, सः त्यप् इति अस्य सम्यक् नाम अनुदात्तत्वात्। एवं खलु। परन्तु आद्युदात्तः अस्ति चेदपि पूर्वपदप्रकृतिस्वरत्वं नाम उदात्तस्य वा स्वरितस्य एव भवति, अनुदात्तस्य तु न भवति इति खलु। इति विषयः अस्माभिः पूर्वं पठितः बहुव्रीहो प्रवृत्त्या पूर्वपदम्। अतः उदात्तस्य एव परिगणनमत्र कार्यं, न तु अनुदात्तस्य इति भावः। कालाः इति द्वितीया समासोऽयं व्याख्यातः कथयति। द्वितीया पुनः अत्यन्तसंयोगे, अत्यन्तसंयोगार्थमिदमिति तत्र पठितं खलु पूर्वम्। अथवा अकर्मकधातुभिर्योगे देशः कालो भावो गन्तव्योद्भाचकर्मसंज्ञक इति वाच्यम् इति वा वक्तव्यम् इति कथयति। त्यबन्त इति त्यब्नेर्ध्रुव इति त्यपु मुहूर्तप्रहसित इति एतद् प्रत्युदाहरणमस्ति। नित्यार्थे किं मुहूर्तप्रहसित इति मुहूर्तं प्रहसितः कथयति। थाथादिस्वरः प्रकृते भवति इति भावः। थाथादिस्वरः नाम अन्तोदात्तता भवति इति भावः।
अत्र तदेव कालाध्वनोरत्यन्तसंयोगे इत्यनेन तत्र नाम किमुक्तं मूले नाम नित्यशब्दः नित्यार्थ किं नाम नित्यार्थता नित्यार्थे प्रकृते मुहूर्तशब्दः न प्रयुक्तः वर्तते एवं खलु समासः तु कदाचित् कालः इत्यनेनैव स्यात् परन्तु नित्यार्थे मुहूर्तशब्दः नास्ति इति कृत्वा प्रकृते पूर्वपदप्रकृतिस्वरत्वं न भवति अपि तु समासस्य इति नैव थाथादिस्वरः इति अन्तोदात्तस्वरः एव भवति इति उच्यते व्याख्याता अग्रे किं कथयन् पश्यामः समासस्य द्वितीया पूर्वपदप्रकृतिस्वरः बाधकः तस्य थाथादिस्वरः तस्यापि पाक्षिकः अपवादः अयम् सम्यक् अपि च या तदेव उदाहरणेषु या व्यवस्था दृष्टा सा व्यवस्था सर्वापि विकल्पेन अस्ति अतः पक्षे समासस्य इति अन्तोदात्तस्वरः अपि यथा यथं द्रष्टव्यः समीचीनम् अग्रिमं सूत्रम् अधुना पठामः व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति ग्रामः मूले उच्यते सूत्रं दृश्यते ग्रामशिल्पिनी इत्यस्ति तत्र ग्रामः इति प्रथमाविभक्तेः एकवचनान्तं भवति शिल्पिनी इति सप्तमीविभक्तेः एकवचनान्तं भवति ईषदन्यतरस्याम् इत्यतः अन्यतरस्याम् इत्यनुवर्तते बहुव्रीहौ प्रभृत्या पूर्वपदम् इत्यतः प्रभृत्या पूर्वपदम् इति अनुवर्तते सम्यक् तत्र उदाहरणं सूत्रार्थः आदौ द्रष्टव्यः शेषपूर्णेन सूत्रार्थः उक्तः वर्तते वा प्रकृत्या व्याख्याता कथयति ग्राम इति स्वरूपग्रहणं शिल्पिनीत्यर्थग्रहणं ततः सूत्रार्थं करोति ग्रामशब्दः पूर्वपदप्रकृतिस्वरः वा स्यात् शिल्पिन्युत्तरपदे इति अस्ति ग्रामनापित इति षष्ठीसमासः ग्रामस्य नापितः ग्रामनापितः एवं खलु ततः ग्रामशब्दः आद्युदात्तः आद्युदात्त इति व्याख्याता कथयति ग्रसेराच इति मनिन् नित्वात् आद्युदात्तः केन नित्यादिर्नित्यं पूर्वं पठितं खलु अतः ग्रा इत्यत्र यः आकारः सः उदात्तः प्रकृतिभावं प्राप्नोति ततः अनुदात्तस्य पदमेकवर्जम् अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः उदात्ताद् अनुदात्तस्य स्वरितः स्वरितात् संहितायाम् अनुदात्तानाम् इति च यथा यथं तत्र प्रवर्तते सम्यक् ग्रामः किं परमनापितः प्रकृते न भवति कुतः ग्रामशब्दप्रसङ्गः नास्ति अपि तु समासस्य इति अन्तोदात्तस्वरतैव भवति इति भावः एवं खलु इति अस्ति अत्र विशेषः ततः आम् शिल्पिनी किं ग्रामरथ्या प्रकृते ग्रामशब्दः पूर्वपदत्वेन अस्ति परन्तु शिल्पिवाचकं पदं परतः नास्ति रथ्या इति शब्दः शिल्पिवाचकभिन्नशब्दः वर्तते अतः प्रकृते पूर्वपदप्रकृतिस्वरः न भवति सम्यक् समासस्य इति अन्तोदात्त समासान्तोदात्तता भवेत् इति चिन्तयामि ततः व्याख्याता अग्रिमसूत्रस्य उदाहरणं कथयन् अस्ति वयं तत्र अग्रिमं सूत्रमधुना पठामः सूत्रं भवति एवं राजा च प्रशंसायाम् इति राजा इति प्रथमविभक्तेः एकवचनान्तं भवति च इति अव्ययपदं भवति प्रशंसायाम् इति सप्तमीविभक्तेः एकवचनान्तं भवति सम्यक् तत्र ग्रामशिल्पिनी इत्यतः शिल्पिनी इत्यनुवर्तते ईषदन्यतरस्याम् इत्यतः अन्यतरस्याम् इत्यनुवर्तते बहुव्रीहौ प्रवृत्त्या पूर्वपदम् इत्यतः प्रवृत्त्या पूर्वपदम् इति अनुवर्तते तत्र सूत्रार्थः द्रष्टव्यः किं कथयति शिल्पिनिवाचिनि परे प्रशंसार्थं राजपदं वा प्रकृत्या
न वा? च ग्रहणं कुतः? अनुक्तसमुच्चयार्थो वा? राजा च पूर्वं किं ग्रामः शिल्पिनी, राजा च प्रशंसायां शिल्पिवाचिनि परे प्रशंसार्थं राजपदं वा प्रकृत्या स्युः। एतावानेव सूत्रार्थः कृतः। च ग्रहणविषये एतावता चर्चा न जाता, पश्यामः। राजनापितः इति कर्मधारये राजगुणाध्यारोपेण उत्तरपदार्थस्य प्रशंसा इति। राजः चासौ नापितश्च, नाम तथा नापितेषु अपि उत्तमः अथवा राजस्थानं मा वहति तथा तस्य कर्मणि स्वकर्मणि तथा नाम शैष्ठ्यं वर्तते इति भावः। पूर्वपदं प्रकृत्या राजन् इति तद् कन्निन्नन्त्वात् आद्युदात्तः भवति, समासान्तस्येति समासान्तस्वरः प्राप्तः, परन्तु पूर्वपदप्रकृतिस्वरत्वं विकल्पेन भवति, पक्षे समासान्तस्वरः खलु। एवमेव राजकुलालः इत्यपि भवति। अत्रापि पूर्वदेव नाम पूर्वपदप्रकृतिस्वरः विकल्पेन भवति इति भावः। समीचीनं। ततः प्रशंसायां किम् इत्युच्यते खलु। राजनापितः प्रकृते प्रशंसार्थः न गम्यते। राज्ञः नापितः इति सामान्येन वा उच्यते। अतः प्रकृते पूर्वपदप्रकृतिस्वरविकल्पविषयः नास्ति, समासान्तोदात्तस्वरः अत्र प्रवर्तते। एवं खलु। ततः शिल्पिनी किं राजहस्ति, हस्ति किं हस्तिनिति नाम हस्ति इति पदं किं शिल्पीवाचकत्वं भजते वा न खलु, तथा नास्ति। अतः प्रकृते अपि पूर्वपदप्रकृतिस्वरत्वं न भवति, अपि तु अत्र समासस्येति अन्तोदात्तता एव अवगन्तव्या इति चिन्तयामि। व्याख्याता कथयति तत्र षष्ठीसमासे च राजयोग्यतया तस्य प्रशंसा अस्तु। सः हि कर्मणि प्रमेणत्वात् राजानं प्रतियोग्यो भवति। राजार्थमित्युक्ते प्रशंसा गम्यते अस्तु इति एतावान् विशेषः। राजा च प्रशंसायाम् इत्यत्र भवति। सम्यक्। अधुना पूर्वपदप्रकृतिस्वरप्रकरणम् अत्र उपसंहृतं भवति। इदानीमग्रे आद्युदात्तप्रकरणम् आरभ्यते। तत्र सूत्रं पठ्यते मूले व्याख्यायाञ्च। आदिरुदात्तः इत्यस्ति। तत्र आदिः इति प्रथमाविभक्तेः एकवचनान्तं भवति। उदात्तः इत्यपि प्रथमाविभक्तेः एकवचनान्तं भवति। अधिकारोऽयम् इत्युच्यते। इदम् अधिकारसूत्रं भवति। तत्र एतत्तु चतुष्षष्टितमं सूत्रं भवति। एकनवतितमं सूत्रम् अत्रैव पादे अग्रे आगमिष्यति, अन्तः इति। ततः पूर्वम् आदिः इत्येतस्य अधिकारो भवति। सम्यक्। अतः आदिः अच् उदात्तः भवति इति अर्थः उत्तरोत्तरम् अस्माभिः द्रक्ष्यते। उदाहरणानि च सूत्रेषु अवलोकयिष्यन्त एव। सम्यक्। व्याख्याता किं कथयति? पूर्वपदम् इत्यस्य इहार्थात् षष्ठ्या विपरिणामः। बहुव्रीहौ प्रकृत्या पूर्वपदमिति खलु, तस्य प्रकृते अत्र प्रयोजनमस्ति इति कृत्वा पूर्वपदस्य आदिः उदात्तः इति अर्थः ग्राह्यः इति कथयति वयम्। सर्वत्र चात्र प्रकरणे पूर्वपदविषये षष्ठ्यर्थे नाम अग्रे अग्रे वयं षष्ठ्यर्थे प्रथमां विभक्तिं पठिष्यामः इति भावः। तच्च उत्तरोत्तरं स्पष्टं भविष्यति। अग्रिमं सूत्रं च वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।
श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। एवञ्च समासस्वरप्रकरणस्यास्य अस्माकं क्रमे दशम एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।